ఓం శ్రీ శ్రీగరుభ్యో నమ శంకరాచార్య విరచిత సౌందర్యలహరి శ్లోకాలు శ్రీవీశృంగాధ్రాదితర కుత్సన పరా सरोषगङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुहसौभाग्यजननी सखीषोस्मेराते मयि जननि दृष्टि स करुणा गति कर्णाभ्यर्णं करुतैव पक्ष्मानि दधति पुराम्भेतुश्चित्ता प्रशमरसविद्रावनफली इमे नेत्रीगोत्र धरपतिकुलोत्तं सकलिके तवा कर्णा ष्टा स्मरशरविलासं कलयतः विभक्ता त्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रा त्रिदयमिदमीशानदयिते पुनः स्रष्टुं रुद्रानो त्रुहिलहरिरुद्रानुपरतान् रजसत्त्वं बिभ्रतमैति गुणानां त्रयमिवा पावित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै ररुनधवलश्यामरुचिभिः न दशो नो गङ्गा तपनतनयेति ध्रुवममुत्रयाणां दीर्धाना मुपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहु सन्तो धरनिधरराजन्यतनये त्वदुन्मेषाज्ञातम् जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवा चपनेन निलीयन्ते तो ये नियतमनिमेषाशफलिकाः हियं च श्रीभद्रा चपुटकवाटं कुवलयम् जहाति प्रत्युषे निशिचविघटया प्रविशति दृशाद्राघीयस्य दरदलितनीलोत्पलरुचा दवीयांशं दीनं स्नपय कृपया मामपि सिवि आनेनायं धन्यो भवति न हर्म्य समकरनि समकरनिपातो हिमकरः आरालं ते पालि युगलमगराजन्यतनये न केषामाधत्ते कुसुमशरकोदण्डकुतुकं तिरश्चिनो यत्र श्रवणपदमुल्लङ्घ्यविलसन् आपाङ्गा व्यासङ्गो दिशति शरसन्दानधिषणा स्फुरद्घण्डाभोगा प्रतिफलतताटङ्कयुगित् स्फुरद्घण्डा भोग प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारोह्या द्रोह्या त्यवनिरधमर्घेन्दुचरणं महावीरोमारः प्रमदपतये सज्जितवती सरस्वत्या सूक्तिरमृतलहरी कौशलहरी पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्काराश्लाघा चलितशिरसः कुण्डलगनो झनत्कारैस्तारैः प्रतिवचनमाचष्ट